गोपिकामण्डले राजमानं लसन्नृत्यबन्धादिलीलानिदानं गलद्दर्पकन्दर्प शोभाभिधानं भजे नन्दसूनं सदानन्दरूपम् व्रजस्त्रीजनानन्दसन्दोहसक्तं सुधावर्षिवंशि निनादानुरक्तं त्रिभङ्गाकृतिस्वीकृतस्वीयभक्तं भजे नन्दसूनं सदानन्दरूपम् स्फुरद्रासलीलाविलासातिरम्यं परित्यक्तगेहादिदासैकगम्यं विमानस्थिता शेषदेवादिनम्यं भजे नन्दसूनं सदानन्दरूपम् स्वलीलारसाद्दुग्धोदमग्नं प्रियस्वामिनि बाहुकं रैकलग्नं रसातैकरूपावबोधं त्रिभङ्गं भजे नन्दसूनं सदानन्दरूपम् रसामोदसम्पादकं मन्दहासं कृताभीरनारि विहारैकरापं प्रकाशीकृतस्वीयनानाविलासं भजे नन्दसूनं सदानन्दरूपम् जितानङ्गसर्वाङ्गशोभाभिरामं क्षमापूरित स्वामिनी वृन्दकामं निजाधीनतावर्तिरामातिवामं भजे नन्दसूनं सदानन्दरूपम् स्वसङ्गीकृतानन्दगोपालबालं वृतस्वीयगोपी मनोवृत्तिपालं कृतानन्दचौर्यादिलीलारसालं भजे नन्दसूनं सदानन्दरूपम् द्रुदाद्रीशगोवर्धनाधारहस्तं परित्रात गोगोपगोपी समस्तं सुराधीश सर्वादिदेव प्रशस्तं भजे नन्दसूनं सदानन्दरूपम् इति श्रीहरिरायाचार्यविरचितं भुजाङ्गप्रयाताष्टकं सम्पूर्णम्। सदा गोपिकामण्डले राजमानं लसन्नृत्यबन्धादिलीलानिदानं गलद्दर्पकन्दर्प शोभाभिधानं भजे नन्दसूनं सदानन्दरूपम् व्रजस्त्रीजनानन्दसन्दोहसक्तं सुधावर्षिवंशि निनादानुरक्तं त्रिभङ्गाकृतिस्वीकृतस्वीयभक्तं भजे नन्दसूनं सदानन्दरूपम् स्फुरद्रासलीलाविलासातिरम्यं परित्यक्तगेहादिदासैकगम्यं विमानस्थिता शेषदेवादिनम्यं भजे नन्दसूनं सदानन्दरूपम् स्वलीलारसाद्दुग्धोदमग्नं प्रियस्वामिनि बाहुकं रैकलग्नं रसातैकरूपावबोधं त्रिभङ्गं भजे नन्दसूनं सदानन्दरूपम् रसामोद
रसामोदसम्पादकं मन्दहासं कृताभीरनारि विहारैकरापं प्रकाशीकृतस्वीयनानाविलासं भजे नन्दसूनं सदानन्दरूपम् जितानङ्गसर्वाङ्गशोभाभिरामं क्षमापूरित स्वामिनी बृन्दकामं निजाधीनतावर्तिरामातिवामं भजे नन्दसूनं सदानन्दरूपम् स्वसङ्गीकृतानन्दगोपालबालं वृतस्वीयगोपी मनोवृत्तिपालं कृतानन्दचौर्यादिलीलारसालं भजे नन्दसूनं सदानन्दरूपम् द्रुदाद्रीशगोवर्धनाधारहस्तं परित्रात गोगोपगोपी समस्तं सुराधीश सर्वादिदेव प्रशस्तं भजे नन्दसूनं सदानन्दरूपम् इति श्रीहरिरायाचार्यविरचितं भुजाङ्गप्रयाताष्टकं सम्पूर्णम्। सदा गोपिकामण्डले राजमानं लसन्नृत्यबन्धादिलीलानिदानं गलदर्पकन्दर्प शोभाभिदानं भजे नन्दसूनं सदानन्दरूपम् व्रजस्त्रीजनानन्दसन्दोहसक्तं सुधावर्षिवंशि निनादानुरक्तं त्रिभङ्गाकृतिस्वीकृतस्वीयभक्तं भजे नन्दसूनं सदानन्दरूपम् स्फुरद्रासलीलाविलासातिरम्यं परित्यक्तगेहादिदासैकगम्यं विमानस्थिता शेषदेवादिनम्यं भजे नन्दसूनं सदानन्दरूपम् स्वलीलारसान्तादुग्धोदमग्नं प्रियस्वामिनि बाहुकं रैकलग्नं रसातैकरूपावबोधं त्रिभङ्गं भजे नन्दसूनं सदानन्दरूपम् रसामोदसम्पादकं मन्दहासं कृताभीरनारि विहारैकरापं प्रकाशीकृतस्वीयनानाविलासं भजे नन्दसूनं सदानन्दरूपम् जितानङ्गसर्वाङ्गशोभाभिरामं क्षमापूरित स्वामिनी बृन्दकामं निजाधीनतावर्तिरामातिवामं भजे नन्दसूनं सदानन्दरूपम् स्वसङ्गीकृतानन्दगोपालबालं वृतस्वीयगोपी मनोवृत्तिपालं कृतानन्दचौर्यादिलीलारसालं भजे नन्दसूनं सदानन्दरूपम् द्रुदाद्रीशगोवर्धनाधारहस्तं परित्रात गोगोपगोपी समस्तं सुराधीश सर्वादिदेव प्रशस्तं भजे नन्दसूनं सदानन्दरूपम्। 「 रूपम्। 「 「 「 「 「 「 」 「 「 」 「 」 「 」 「 」 " 」 「 " 」 " 」 " 」 " 「 」 " 」 " 」 " 」 " 」 " 」 " 「 」 " " " 「 " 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
विराजमानं लसन्नृत्यबन्धादिलीलानिदानं गलदर्पकन्दर्प शोभाभिधानं भजे नन्दसूनं सदानन्दरूपम् व्रजस्त्रीजनानन्दसन्दोहसक्तं सुधावर्षिवंशि निनादानुरक्तं त्रिभङ्गाकृतिस्वीकृतस्वीयभक्तं भजे नन्दसूनं सदानन्दरूपम् स्फुरद्रासलीलाविलासातिरम्यं परित्यक्तगेहादिदासैकगम्यं विमानस्थिता शेषदेवादिनम्यं भजे नन्दसूनं सदानन्दरूपम् स्वलीलारसाद्दुग्धोदमग्नं प्रियस्वामिनि बाहुकं रैकलग्नं रसातैकरूपावबोधं त्रिभङ्गं भजे नन्दसूनं सदानन्दरूपम् रसामोदसम्पादकं मन्दहासं कृताभीरनारि विहारैकरापं प्रकाशीकृतस्वीयनानाविलासं भजे नन्दसूनं सदानन्दरूपम् जितानङ्गसर्वाङ्गशोभाभिरामं क्षमापूरित स्वामिनी वृन्दकामं निजाधीनतावर्तिरामातिवामं भजे नन्दसूनं सदानन्दरूपम् स्वसङ्गीकृतानन्दगोपालबालं वृतस्वीयगोपि मनोवृत्तिपालं कृतानन्दचौर्यादिलीलारसालं भजे नन्दसूनं सदानन्दरूपम् द्रुदाद्रीशगोवर्धनाधारहस्तं परित्रात गोगोपगोपी समस्तं सुराधीश सर्वादिदेव प्रशस्तं भजे नन्दसूनं सदानन्दरूपम् इति श्रीहरिरायाचार्यविरचितं भुजाङ्गप्रयाताष्टकं सम्पूर्णम्। सदा गोपिकामण्डले राजमानं लसन्नृत्यबन्धादिलीलानिदानं गलदर्पकन्दर्प शोभाभिधानं भजे नन्दसूनं सदानन्दरूपम् व्रजस्त्रीजनानन्दसन्दोहसक्तं सुधावर्षिवंशि निनादानुरक्तं त्रिभङ्गाकृतिस्वीकृतस्वीयभक्तं भजे नन्दसूनं सदानन्दरूपम् स्फुरद्रासलीलाविलासातिरम्यं परित्यक्तगेहादिदासैकगम्यं विमानस्थिता शेषदेवादिनम्यं भजे नन्दसूनं सदानन्दरूपम् स्वलीलारसाद्दुग्धोदमग्नं प्रियस्वामिनि बाहुकं रैकलग्नं रसातैकरूपावबोधं त्रिभङ्गं भजे नन्दसूनं सदानन्दरूपम् रसामोदसम्पादकं मन्दहासं कृताभीरनारि
विहारैकरापं प्रकाशीकृतस्वीयनानाविलासं भजे नन्दसूनं सदानन्दरूपम् जितानङ्गसर्वाङ्गशोभाभिरामं क्षमापूरित स्वामिनी बृन्दकामं निजाधीनतावर्तिरामातिवामं भजे नन्दसूनं सदानन्दरूपम् स्वसङ्गीकृतानन्दगोपालबालं वृतस्वीयगोपी मनोवृत्तिपालं कृतानन्दचौर्यादिलीलारसालं भजे नन्दसूनं सदानन्दरूपम् द्रुदाद्रीशगोवर्धनाधारहस्तं परित्रात गोगोपगोपी समस्तं सुराधीश सर्वादिदेव प्रशस्तं भजे नन्दसूनं सदानन्दरूपम् इति श्रीहरिरायाचार्यविरचितं भुजाङ्गप्रयाताष्टकम् सम्पूर्णम्। सदा गोपिकामण्डले राजमानं लसन्नृत्यबन्धादिलीलानिदानं गलदर्पकन्दर्प शोभाभिदानं भजे नन्दसूनं सदानन्दरूपम् व्रजस्त्रीजनानन्दसन्दोहसक्तं सुधावर्षिवंशि निनादानुरक्तं त्रिभङ्गाकृतिस्वीकृतस्वीयभक्तं भजे नन्दसूनं सदानन्दरूपम् स्फुरद्रासलीलाविलासातिरम्यं परित्यक्तगेहादिदासैकगम्यं विमानस्थिता शेषदेवादिनम्यं भजे नन्दसूनं सदानन्दरूपम् स्वलीलारसान्तादुग्धोदमग्नं प्रियस्वामिनि बाहुकं रैकलग्नं रसातैकरूपावबोधं त्रिभङ्गं भजे नन्दसूनं सदानन्दरूपम् रसामोदसम्पादकं मन्दहासं कृताभीरनारि विहारैकरापं प्रकाशीकृतस्वीयनानाविलासं भजे नन्दसूनं सदानन्दरूपम् जितानङ्गसर्वाङ्गशोभाभिरामं क्षमापूरित स्वामिनी बृन्दकामं निजाधीनतावर्तिरामातिवामं भजे नन्दसूनं सदानन्दरूपम् स्वसङ्गीकृतानन्दगोपालबालं वृतस्वीयगोपी मनोवृत्तिपालं कृतानन्दचौर्यादिलीलारसालं भजे नन्दसूनं सदानन्दरूपम् द्रुदाद्रीशगोवर्धनाधारहस्तं परित्रात गोगोपगोपी समस्तं सुराधीश सर्वादिदेव प्रशस्तं भजे नन्दसूनं सदानन्दरूपम् इति श्रीहरिरायाचार्यविरचितं भुजाङ्गप्रयाताष्टकम् सम्पूर्णम्।